गतदिने अस्माभिः प्रौढमनोरमायाः कारकप्रकरणम् अधीतं। तत्रापि पश्य मृगो धावति इत्यत्र धावनस्य दृशिक्रियायां वैशिष्ट्यं पठितम्। अर्थात् मन्मते वैयाकरणमते यदा क्रियामुख्यविशेष्यकः आख्यातस्थले धात्वर्थमुख्यविशेष्यकः शाब्दबोधः अङ्गीक्रियते तदा धात्वर्थस्य धावनस्य दृशिक्रियायां कर्मत्वम् अवगतम्। एवमेव पचति भवति इत्यत्र पचधात्वर्थस्य पाकस्य भवनक्रियायां कर्तृत्वेन अन्वयः अवगतः इति वैयाकरणानां सिद्धान्तः। अत्र नैयायिकः पुनरेकवारं वदति, भो पश्य मृगो धावति इत्यत्र धावनस्य यदा दृशिक्रियायां कर्मत्वेन अन्वयः अङ्गीक्रियते तदा पश्य मृगो धावति इति वाक्यजन्यः यः बोधः स बोधः क्रियाविशिष्ट क्रियान्तरविशेष्यकः बोधः भवति। अर्थात् क्रियायाः क्रियान्तरे वैशिष्ट्यं प्रतीयते। क्रियाविशिष्ट क्रियान्तरबोधः न जायते नानुभूतः। एवमेव पचति भवति इत्यत्र पचधात्वर्थस्य पाकस्य कर्तृत्वसम्बन्धेन भूधात्वर्थे भवनक्रियायाम् अन्वयाङ्गीकारे क्रियाविशिष्टक्रियान्तरबोधः भवति। स च बोधः नानुभूतः। अतः कथं भवता वैयाकरणैः क्रियाविशिष्टक्रियान्तरबोधः अङ्गीक्रियते? तदुत्तरं दातुमिदानीं प्रवर्तते वैयाकरणः। प्रश्नः तदेव अस्ति, न च तिङन्तस्थले क्रियाविशिष्टक्रियान्तरबोधो न जायते एवेति वाच्यम्। अर्थात तिङन्तस्थले क्रियाविशिष्टक्रियान्तरबोधो न जायते, किन्तु इदानीं वैयाकरणैः पश्य मृगो धावति इत्यत्र क्रियाविशिष्टक्रियान्तरबोधः अङ्गीक्रियते। यतः आख्यातस्थले धावनस्य प्राधान्यात् तद्विशिष्टं दर्शनमिति बोधः अस्माभिः वैयाकरणैः अङ्गीक्रियते। एवञ्च क्रियाविशिष्टक्रियान्तरबोधः भवता अङ्गीक्रियते, किन्तु क्रियाविशिष्टक्रियान्तरबोधः अनुभवविरुद्धः इदानीं नैयायिकेन उक्तं। तदा वदति वैयाकरणः, भो कस्य कीदृशः बोधः इति त्वया किमपि तत्र वक्तुं न शक्यते। यस्य यादृशी व्युत्पत्तिः यादृशः संस्कारः तादृशः एव तस्य बोधः जायते। यथा भवतां नैयायिकानां व्युत्पत्तिः प्रथमान्तार्थविशेष्यकबोधः जायते, अस्माकं वैयाकरणानां क्रियान्तरविशिष्टक्रियान्तरबोधः व्युत्पत्तिसिद्धः वर्तते। अतः मन्मते तादृशः बोधः न भवति इति वक्तुं न शक्यते। अतएव कैश्चित् आख्यातस्थले प्रत्यार्थमुख्यविशेष्यकः शाब्दबोधः, वैयाकरणैस्तावत् धात्वर्थमुख्यविशेष्यकः शाब्दबोधः, क्वचित् फलमुख्यविशेष्यकः शाब्दबोधः, यस्य यस्य यादृशः संस्कारः यादृशी वासना तत्तच्छास्त्रवासनावशात् तादृशः तादृशः बोधः जायते एव। अतः अस्माकं वैयाकरणानां क्रियाविशिष्टक्रियान्तरबोधे व्युत्पत्तिर्वर्तते। अतः ईदृशः बोधः न जायते इति त्वया नैयायिकेन प्रतिपादयितुं न शक्यते। अतः पश्य मृगो धावति इत्यत्र क्रियाविशिष्टक्रियान्तरबोधः जायते एव। पचति भवति इत्यत्रापि पाकक्रियाविशिष्टं भवनम् एवं रूपेण क्रियाविशिष्टक्रियान्तरबोधः भवति। तत्र भवता आपत्तिः दातुं न शक्यते। तदेव वदति, न च तिङन्तस्थले क्रियाविशिष्टक्रियान्तरबोधः न जायत एवेति वाच्यम्। उत्तरमिदानीं तथैव व्युत्पन्नानां तादृशबोधस्य दुर्वारत्वात्। तथा एव यस्य व्युत्पत्तिः तथा एव यस्य संस्कारः तस्य तादृशः बोधः त्वया अपाकर्तुं न शक्यते। अतएव पाणिनिना एकं सूत्रमपि रचितं, प्रत्यार्थ प्रधानवचनम् अशिष्यं बोधस्य अन्य प्रमाणसिद्धत्वात्। अर्थात बोधः स्वस्वव्युत्पत्त्यनुसारी भवति। यस्य यस्य दार्शनिकस्य यादृशी व्युत्पत्तिः तादृशः एव बोधः भवति। बोधे प्रतिबन्धः भवता कर्तुं न शक्यते। अतः वैयाकरणानां क्रियाविशिष्टक्रियान्तरबोधे व्युत्पत्तिरस्ति। अतः पश्य मृगो धावति पचति भवति इत्यत्र धावन विशिष्टदर्शनं पाकविशिष्टं भवनम् एतादृशः
यदि क्रिया विशिष्ट क्रियांतर बोधः भवति तदा त्वया तस्य बोधस्य अपाकरणं वारणं कर्तुं न शक्यते इति उत्तरं दत्तं। तदा नैयायिकः वदति भो भवेन्नाम किन्तु असाधुत्वं तु वक्तुं शक्यते। कथम् एवं वदति? भवद्भिः ज्ञायते नैयायिकानां वैयाकरणानाञ्च शक्तिविषये कश्चन विवादः वर्तते। न केवलं नैयायिकैः साकम् अपि तु मीमांसकैश्च साकमपि अस्माकं शक्तिसन्दर्भे विवादः वर्तते। कस्तावत् विवादः, किं तावत् वैमत्यं तत्र भवद्भिः सर्वैः ज्ञातमेव। वैयाकरणाः यथा साधुषु शब्देषु शक्तिम् अङ्गीकुर्वन्ति तद्वदेव अपभ्रंशेषु अपि असाधु शब्देष्वपि शक्तिं वदन्ति। नैयायिकाः मीमांसकाः असाधुषु शब्देषु शक्तिर्नास्तीति वदन्ति। तत्र शक्तिभ्रमाद् अर्थबोधः एवं स्थितिः वर्तते। तत्र ते इदानीं मां प्रति वदन्ति भो यथा त्वया उच्यते साधौ अपि शक्तिः असाधौ अपि शक्तिः, यथा साधु शब्देन अर्थबोधः तथा असाधु शब्देनापि अर्थबोधः भवनमते वैयाकरणमते भवति। अतएव हरिः वदति अर्थप्रत्यायनाभेदे नियमः पुण्यपापयोः। केवलं साधुभिः शब्दैः यदा अर्थबोधः क्रियते तदा पुण्यम्, असाधुभिः शब्दैः अर्थबोधे संवृत्ते पापं यानेव भेदः इति वैयाकरणैः प्रोच्यते। तर्हि भवेन्न क्रिया विशिष्ट क्रियांतरबोधः भवद्भिः अङ्गीक्रियतां तत्र अस्माकम् आपत्तिर्नास्ति, बोधः जायतां, किन्तु क्रिया विशिष्ट क्रियांतरबोधे अस्य वाक्यस्य साधुत्वं नास्तीति उच्यताम्। असाधुता तु अस्त्येव। अयम् आक्षेपः वैयाकरणं प्रति नैयायिकः करोति। तदा उत्तरं ददाति वैयाकरणः, एवं नास्ति भो। कस्मिन् अर्थे कस्य शब्दस्य साधुत्वं, कस्मिन् अर्थे कीदृशस्य वाक्यस्य साधुत्वम् अयं निर्णयः ऋषिभिः क्रियते। साधुत्वानुशासनार्थं प्रवृत्ताः ये ऋषयः पाणिन्यादयः पतञ्जलि प्रभृतयः तैः यस्मिन् अर्थे यस्य शब्दस्य यादृश विशिष्टे अर्थे यस्य पदसमूहस्य साधुत्वम् अङ्गीकृतं तस्मिन् अर्थे तस्य साधुत्वं नास्ति इति त्वया वक्तुं न शक्यते इति वैयाकरणानाम् उत्तरं। तर्हि किं जातं? पाककर्तृकं भवनम् इति विशिष्टे अर्थे पचति भवति इत्यस्य साधुत्वं भाष्यकृता पतञ्जलिना अङ्गीकृतं। तथैव पश्य मृगो धावति इति वाक्यसमूहस्य मृगकर्तृक धावन क्रिया विशिष्ट दर्शनं विशिष्टं दर्शनम् इत्यर्थे पश्य मृगो धावति इत्यस्य वाक्यस्वरूपस्य विशिष्टे अर्थे साधुत्वं पतञ्जलिना अङ्गीकृतं चेत् तर्हि अस्मिन् अर्थे अनयोः साधुत्वं नास्ति इत्यपि त्वया इदानीं वक्तुं न शक्यते। तदेव वदति इदानीं सर्वादौ न च तिङन्तस्थले क्रिया विशिष्ट क्रियांतरबोधो न जायत एवेति वाच्यं न च वाच्यं कुतः तथैव व्युत्पन्नानां तादृशबोधस्य दुर्वारत्वात्। पुनः ईदृशे अर्थे साधुत्वं नेष्टम् इत्यपि न, कुतः साधुत्वानुशासनार्थं प्रवृत्तैः पतञ्जलि प्रभृतिभिः ऋषिभिः अस्य वाक्यस्य साधुत्वस्य अङ्गीकृतत्वात् इति उत्तरमिदानीं दत्तम्। अर्थात् यस्य ऋषेः साधुत्वे प्रामाण्यं वर्तते स ऋषिः अस्य वाक्यस्य साधुत्वम् अङ्गीकरोति। त्वया उच्यते क्रिया विशिष्ट क्रियांतरबोधे पश्य मृगो धावति इत्यस्य साधुत्वं नास्ति, अथवा क्रिया विशिष्ट क्रियांतरबोधे पचति भवति, त्वं पचसि भवति, पक्ष्यति भवति इत्यादीनां वाक्यानां साधुत्वं नास्ति इत्यपि वक्तुं न शक्यते। यतः भाष्यकारादिभिः एतेषां विशिष्टे अर्थे साधुत्वम् अङ्गीकृतं वर्तते। तदेव वदति ईदृशे अर्थे साधुत्वं नेष्टम् इत्यपि न, साधुत्वानुशासनार्थं प्रवृत्तैरेव पतञ्जलि प्रभृतिरेव तस्य साधुत्वस्य अङ्गीकारात्, तस्य नाम साधुत्वस्य स्वीकारात् अङ्गीकारात् इत्यर्थः। इदानीं तत्र यथा भगवतः पतञ्जलेः साधुत्वविषये प्रामाण्यं प्रदर्शितं
ग्रंथकर्त्रा भट्टोजिदीक्षितेन तथैव पाणिनेः अपि स्वीकृतिम् इदानीं वक्तुम् आरभते। भगवान् पाणिनिरपि क्रियाविशिष्टक्रियान्तरबोधे वाक्यानां साधुत्वम् अङ्गीकरोति। कथं ज्ञायते तदा वदति। एकं सूत्रं लकारार्थप्रकरणे भवद्भिः सर्वैः पठ्यते। धातुसम्बन्धे प्रत्ययाः। धातुसम्बन्धे इत्यत्र धातुपदेन धात्वर्थः लक्ष्यते। अर्थात् द्वयोः धात्वर्थयोः सम्बन्धे सति लडादयः प्रत्ययाः अन्यस्मिन् कालेऽपि भवन्ति। यथा वसन ददर्श, अत्र मुख्या या क्रिया दर्शनक्रिया सा अतीतकालिकी क्रिया। तत्सम्बन्धे सति गुणभूता या क्रिया वासक्रिया तदवाचकात् धातोः लट् लकारस्यापि प्रयोगः भवति। एवं तत्र स्थितिर्वर्तते। अतएव वसन ददर्श इत्यत्र वसन इति नैव वर्तमानकाले, यथा वर्तमान सामीप्ये वर्तमानवदवा इत्यादिना भविष्यति कालेपि भूतकालेपि तत्र लट् प्रत्ययः भवति। तद्वदेव वसन इत्यत्र लट् लकारः नैव अत्र वर्तमाने अपितु प्रधानक्रिया या वर्तते तद्वाचकात् धातोः यस्मिन् काले प्रत्ययः विहितः तमेव कालं ब्रुवाणः अत्र लट् लकारः। एवञ्च वसन ददर्श इत्यत्र वासक्रियायाः दर्शनक्रियया साकं यदा सम्बन्धः तदा तदधिकारे लडादयः प्रत्ययाः प्रोक्ताः सन्ति। अतः क्रियाविशिष्टक्रियान्तरबोधः पाणिनिनापि इष्यते। यदि क्रियाविशिष्टक्रियान्तरबोधः न स्यात् तर्हि कथमिदं सूत्रं पाणिनिः ब्रूयात् धातुसम्बन्धे प्रत्ययाः इति। अतः धात्वर्थयोः सम्बन्धः धातुसम्बन्धः इत्यत्र उच्यते। तत्र महान् प्रकरणः अवश्यमेव स विषयः अस्माभिः पृथक्तया पठनीयः। अतएव वसन ददर्श इत्यस्य उषित्वा ददर्श इत्यर्थः, अर्थात् अतीतकालिक वासकर्तृकर्तृकं दर्शनम् इत्येवं रूपेण तत्र तत्र बोधः जायते। अतः क्रियाविशिष्टक्रियान्तरबोधः धातुसम्बन्धे प्रत्ययाः इति सूत्रं निर्माय भगवान् पाणिनिरपि प्रमाणीकरोति यत् क्रियाविशिष्टक्रियान्तरबोधः जायत एव। एवञ्च तदेव वदति। धातुसम्बन्धाधिकार व्युत्पादिते पुरीम अवसकन्द इत्यादौ तस्य आवश्यकत्वाच्च तस्य नाम क्रियाविशिष्टक्रियान्तरबोधस्य आवश्यकत्वमपि अस्ति। अन्यथा धातुसम्बन्धे व्युत्पादितानां प्रत्ययानां साधुत्वं यत् पाणिनिना प्रोक्तं तत्साधुत्वम् इदानीं न स्यात्। अतः क्रियाविशिष्टक्रियान्तरबोधः न जायते इति त्वया वक्तुं न शक्यते। भगवता पतञ्जलिना भगवता पाणिनिना क्रियाविशिष्टक्रियान्तरबोधस्य अङ्गीकृतत्वात्। तत्रत्यमेव इदानीं पद्यं दीयते। पद्यं वर्तते तत्र पुरीम अवस्कन्द लुनीः नन्दनं मुषाणरत्नानि हरामराङ्गनाः हर अमराङ्गनाः इति छेदः। पुनः अस्ति विगृह्य चक्रे नमुची द्विषा बलीय इत्थम अस्वास्थ्यम अहर दिवम दिवः। अर्थात नमुची द्विषा इंद्रेण सह द्वेषं प्राप्य विरोधं प्राप्य बली रावणः अमरावत्याः अस्वास्थ्यं चकार इति प्रसंगः वर्तते। अस्वास्थ्यकरणं कथमस्ति विशेषः तदा विशेषक्रियाः अस्मिन् पद्ये आगताः सन्ति। काका पुरीम अवस्कन्द पुरी कर्मकम् अवस्कन्दनं नन्दनवनस्य लवनं छेदनं रत्नानां तत्र चौरः पुनश्च अमराङ्गनानां देवानां याः स्त्रियः तासां हरणम् इत्येवं विशेषक्रिया या वर्तते तैः तदभिन्नम् अस्वास्थ्यकर्मकं सामान्यक्रिया इति बोधः जायते। अत्र चक्रे इति क्रिया सामान्यं तया क्रियया साकम् अवस्कन्दादिभिः क्रियाभिः सह तस्याः सामान्यक्रियायाः सम्बन्धः भवति। सम्बन्धे सति धातुसम्बन्धे प्रत्ययाः ये उक्ताः सन्ति ते प्रत्ययाः तत्र भवन्ति। अतः यथा अस्मिन् पद्ये
बसन ददर्श इत्यादिषु उदाहरणेषु द्वयोः धात्वर्थयोः सम्बन्धः अस्माभिः दृष्टः। सम्बन्धे सति ते ते प्रत्ययाः पाणिनिना विहिताः सन्ति। अतः क्रिया विशिष्ट क्रियांतरबोधः नैव जायते, अथवा क्रिया विशिष्ट क्रियांतरबोधे तत्तद्वाक्यस्वरूपस्य असाधुत्वं भवता नैयायिकेन प्रतिपादयितुं न शक्यते। यतः क्रिया विशिष्ट क्रियांतरबोधे येषां व्युत्पत्तिः तेषां तादृशः बोधः भवति। अथ च क्रिया विशिष्ट क्रियांतरबोधे तत्तद्वाक्यानां साधुत्वमपि वैयाकरणैः तत्र अंगीकृतं वर्तते, पाणिन्यादिभिः अंगीकृतं वर्तते। एतावता अस्य वाक्यस्य तस्मिन् अर्थे साधुत्वं न इत्यपि वक्तुं न शक्यते। एतावत्पर्यन्तं साधितं। किं साधितं? आख्यातस्थले धात्वर्थस्य प्राधान्यं ग्रंथकर्त्रा प्रतिपादितम्। अर्थात् पश्य मृगो धावति इत्यादिषु स्थलेषु धातुना उपस्थाप्यः यः व्यापारः तस्य प्राधान्यं न तु प्रथमान्तार्थ मुख्य विशेष्यकः न वा तत्तदाख्यातस्थले प्रत्ययार्थस्य तिङर्थस्य प्राधान्यम् एवं नास्ति इति प्रतिपादितम्। इत्थं प्रतिपादनेपि कश्चन दोषः आगतः। कः दोषः? इदानीं पश्यतु। पश्य मृगो धावति एवं स्थितिः वर्तते। पूर्वं किञ्चित् अहं वदामि। भवता ज्ञायते एव तत्र असत्त्वभूतः भावश्च तिङपदैरभिधीयते। तिङन्तपदैः अथवा तिङप्रकृतिभिः धातुभिः असत्त्वभूतः भावः प्रतिपाद्यते इति स्थितिः वर्तते। अर्थात् पचति गच्छति पठति इत्यादिषु स्थलेषु तिङन्तपदैः प्रतीयमाना क्रिया असत्त्वभूता क्रिया भवति इत्यत्र सर्वेषां सम्मतिः। पाकः इत्यादिषु स्थलेषु घयादि प्रत्ययेन उपस्थापिता या क्रिया सा सिद्धा क्रिया अथ च सत्त्वभूता क्रिया। तत्र लिंगस्य कारकस्य संख्यायाश्च अन्वयः भवति घय प्रत्ययादिना उपस्थापितायां क्रियायां। किन्तु तिङन्तपदैः उपस्थापिता या क्रिया, अथवा एवं वक्तुं शक्यते कृदन्तस्थलं भवेत् तिङन्तस्थलं वा भवेत्, सर्वत्रैव धातुना यदा क्रिया उपस्थाप्यते सा क्रिया साध्या क्रिया अथ च असत्त्वभूता क्रिया। अतएव पचति इत्यत्र तु कृत प्रत्ययः नास्ति, अत्र पच धातुः वर्तते। तेन धातुना उपस्थापिता पाकक्रिया असत्त्वभूता। एवमेव पाकः इत्यत्र पदद्वयं प्रकृतिः प्रत्ययश्च। प्रत्ययेन घया उपस्थापिता या क्रिया सा तु सिद्धा सत्त्वभूता, किन्तु प्रकृतिभूतेन धातुना पच धातुना उपस्थापिता पाकक्रिया तु साध्या एव भवति, अथ च असत्त्वभूता एव भवति। अतएव अस्तोकं पाकः इत्यपि भवति, अस्तोकः पाकः इत्यपि द्वौ प्रयोगौ जायेते। यदा अस्तोकपदार्थस्य धातुपस्थापितायां क्रियायाम् अन्वयः तदा अस्तोकमिति। यतो हि कारकाणां धातुवाच्य साध्यक्रियायामेव अन्वयः इति नियमः वर्तते। यदा अस्तोकपदार्थस्य घयादि उपस्थापितायां क्रियायाम् अन्वयः तदा अस्तोकः पाकः, अस्तोकौ पाकौ, अस्तोकाः पाकाः एवं रूपेण तत्र सत्त्वभूतत्वम् अथ च सिद्धत्वं क्रियायां प्रतीयते। एवं स्थितिः वर्तते। इदानीं असत्त्वभूतत्वं सत्त्वभूतत्वं च किं लक्षणं भवद्भिः ज्ञायते। तत्र उच्यते लिङ्गसंख्याकारका अनन्वयित्वं लिङ्गसंख्याकारकान्वित्वम् अन्वयित्वं सत्त्वभूतत्वं, लिङ्गसंख्याकारका अनन्वयित्वम् असत्त्वभूतत्वम् इति असत्त्वभूतस्य लक्षणं प्रतिपादितं वर्तते। इदानीं वदति पश्य मृगो धावति इत्यत्र धावनस्य दृशिक्रियायां यदा कर्मत्वं भवद्भिः वैयाकरणैः अंगीक्रियते तदा धात्वर्थे धावने कर्मत्वम् आगतम्, अर्थात् तत्र कारका अन्वयित्वम् इदानीं संवृत्तम्। यदि कारकत्वम् आगतं तदा असत्त्वभूतत्वं नैव घटते। धातुना उपस्थाप्या क्रिया तु असत्त्वभूता भवति, किन्तु धावने धात्वर्थे यदि कर्मत्वम् आगतं
पचति भवति इत्यत्र पाकक्रियायां कर्तृकारकत्वम् आगतं तदा कारकान्वयित्वेन कर्मान्वयित्वेन कर्तृकारकान्वयित्वेन च तत्र पचति इत्यत्र पचधात्वर्थस्य पस्य मृगो धावति इत्यत्र धावनस्य च असत्त्वरूपता भज्येत इदमिदानीम् उक्तं नैयायिकेन इयं शङ्का उत्थापिता नैयायिकेन तदा वैयाकरणः उत्तरं ददाति तत्र लिङ्गसङ्ख्याकारक सामान्या अनन्वयित्वम् असत्त्वभूतत्वम् अस्माभिः नोच्यते अपितु असत्त्वभूतत्वं किम् इदानीं ग्रन्थकारः वदति पूर्वं ननु सिद्धान्ते इत्यस्य अभिप्रायः क्रिया विशिष्ट क्रियान्तरबोधः जायते क्रिया विशिष्ट क्रियान्तरबोधे पस्य मृगो धावति इति वाक्यस्य साधुत्वम् अंगीक्रियते पाकक्रिया विशिष्ट भवने क्रिया विशिष्ट क्रियान्तरे पचति भवति इत्यस्य साधुत्वे अंगीकृते सति वैयाकरणानां सिद्धान्ते इदं तावत् दूषणं किं दूषणम् आख्यातवाच्य क्रियायाः अपि अर्थात् तिगन्तवाच्य क्रियायाः अपि कर्तृत्व कर्मत्व स्वीकारे तस्याः असत्त्वरूपत्वं भज्येत इति चेत् न अर्थात् धावति इत्यत्र आख्यातवाच्या या धावनक्रिया तस्यां धावनक्रियायां कर्मत्वाङ्गीकारे पचति भवति इत्यत्र आख्यातवाच्यायां पाकक्रियायां कर्तृत्वस्य च अंगीकारे इदानीम् आख्यातवाच्यायाः क्रियायाः यद् असत्त्वरूपत्वम् अस्माभिः श्रुतं तस्य भङ्गः भवति असत्त्वरूपता तस्याः क्रियायाः भज्येत इति चेत् न कुतः इदानीम् असत्त्वस्य भिन्नमेव लक्षणम् अस्माभिः सम्पाद्यते किं तावद् लक्षणं लिङ्गसङ्ख्ययोः कर्तृकर्मेतरकारकस्य च अभावमात्रेण तथात्वोपपत्तेः अर्थात् असत्त्वरूपत्वं नाम किम् यस्मिन् पदार्थे यस्मिन् अर्थे किं किं नास्ति अर्थात् लिंगम नास्ति संख्या नास्ति अथ च कर्तृकर्मेतरकारकं नास्ति यदि कर्तृत्वं कर्मत्वं क्वचित् वर्तते अथापि कर्तृत्वं कर्मत्वं असत्त्वरूपतायाः बाधकं नास्ति तर्हि पश्यतु पश्य मृगो धावति इत्यत्र धावनक्रियायाः दृशिक्रियायां कर्मत्वेन तावदन्वयः वर्तते अर्थात् धावने कर्मत्वमस्ति पचति भवति इत्यत्र कर्तृत्वमस्ति किन्तु कर्तृकर्मेतरकारकं करणादिकारकम् अत्र नास्ति अर्थात् करणादिशक्तिः धावने पाके वा नास्ति अतः इदानीं किं जातं लक्षणं संघटते किं किम् अस्ति पश्य मृगो धावति इत्यत्र धावने लिंगं नास्ति संख्यापि नास्ति अथ च कर्तृकर्मेतर करणादिशक्तिरपि नास्ति यतः धावनस्य कर्मत्वात् पचति भवति इत्यत्र पाकस्य कर्तृत्वात् अर्थात् इदानीम् असत्त्वभूतत्वं नाम किं तर्हि सामान्येन इदं वक्तुं शक्यते किं वक्तुं शक्यते लिङ्गसङ्ख्या अनन्वयित्वे सति पुनः कर्तृकर्मेतरकारका अनन्वयित्वम् इदं च लक्षणम् अत्र पश्य मृगो धावति पचति भवति इत्यत्र घटते एतावता धावनस्य पाकस्य क्रियान्तरे कर्मत्वस्य कर्तृत्वस्य च अंगीकारे असत्त्वरूपतायाः भञ्जनं भङ्गः न भवति इति वैयाकरणैः अत्र प्रतिपाद्यते तदेव वदति ननु सिद्धान्ते आख्यातवाच्य क्रियायाः अपि कर्तृत्वकर्मत्व स्वीकारे तस्यानां क्रियायाः असत्त्वरूपत्वम् असत्त्वरूपता असत्त्वभूतत्वं भज्येत इति चेत् न कुतः लिङ्गसङ्ख्ययोः कर्तृकर्मेतरकारकस्य च अभावमात्रेण तथात्वोपपत्तेः तथात्वं नाम असत्त्वरूपत्वस्य उपपत्तिर्भवति अर्थात् यस्मिन् पदार्थे लिङ्गस्य अभावः संख्यायाः अभावः अथ च कर्तृकर्मेतरकारकस्य अभावः कर्तृकर्मेतरकारकस्य नाम अर्थात् कर्तृत्वशक्तिः कर्मत्वशक्तिः या वर्तते ताभ्यां शक्तिभ्यां भिन्ना या खलु करणत्वादिशक्तिः तस्याः करणत्वादिशक्तेर् यदि तत्र अभावः तदा सपदार्थः असत्त्वभूतः पदार्थः वक्तुं शक्यते अतः इदानीं पश्य मृगो धावति इत्यत्र दृशिक्रियायां
धावन पदार्थस्य कर्मत्वांगीकारेपि कर्मत्वशक्तिः तत्र वर्तते, किन्तु कर्मत्वेतर करणत्वादिशक्तिः धावने नास्ति। अथ च लिंगस्यापि अभावः, संख्यायाः अभावः, एतावता असत्वरूपता धावनक्रियायाः तत्र सुरक्षिता भवति। असत्वरूपतायाः भङ्गः इदानीं न भवति इति वैयाकरणैः प्रतिपादितं। तदेव वक्ति लिंगसंख्ययोः कर्तृकर्मेतरकारकस्य च अभावमात्रेण तथात्वोपपत्तेः एकः पक्षः। द्वितीयः पक्षः दीयते कर्मत्वस्य प्रकारतया अन्वयाभ्युपगमाद् वा इत्यन्यत्र विस्तरः। अथवा पक्षान्तरं दीयते कर्मत्वं कर्तृत्वं प्रकारतया तत्र न भासते। तत्र पक्षद्वयम् इतः प्राक् प्रतिपादितमासीत्। शब्दाध्यारवादे ईदृशे स्थले कर्मत्वम् अपदार्थत्वात् संसर्गतया भासते इति प्रोक्तम्। मनमते वैयाकरणानां मते कर्मत्वं तावत् प्रकारतयापि भासते संसर्गतयापि भासते इति पक्षान्तरम् इतः प्राक् प्रतिपादितम्। इदानीं वदति तत्र शेषे षष्ठी इत्यादिषु सूत्रेषु भगवता भाष्यकृता तत्र उक्तं वर्तते कष्टं श्रितः इत्यत्र क्रियाकर्मभावसम्बन्धस्य यथा द्वितीया वाचिका तथैव स्वस्वामिभावसम्बन्धस्य षष्ठी वाचिका, अथवा एवम् अस्ति तत्र यथा स्वस्वामिभावसम्बन्धस्य षष्ठी वाचिका तद्वदेव कष्टं श्रितः इत्यत्र क्रियाकर्मभावसम्बन्धस्य द्वितीया वाचिका इत्येवं रूपेण भगवता भाष्यकृता प्रोक्तं वर्तते। अतः पदजन्योपस्थितिविषयस्य विभक्तिविषये संसर्गत्वमेव सर्वत्र भगवता पतञ्जलिना उररीकृतम्। एवञ्च तत्र कर्मत्वं यदा संसर्गः भवति तदा कर्मान्वयित्वं पदार्थे नास्ति, अपितु कर्मत्वेन सम्बन्धेन तस्य क्रियायाम् अन्वयः। कर्मान्वयित्वं धावनस्य कर्तृत्वेव अन्वयः पाकस्य न भवति, अपितु कर्तृत्वसम्बन्धेन कर्मत्वसम्बन्धेन इदानीं द्वयोः क्रिययोः परस्परम् अन्वयः। तत्र धावनस्य अत्र अवगन्तव्यं यदा अस्माभिः संसर्गत्वमेव अङ्गीक्रियते तदा कर्मत्वं धावने नास्ति, अपितु कर्मत्वः संसर्गः। पदार्थः इत्यपि वक्तुं न शक्यते। कर्मत्वं संसर्गः अर्थात् कर्मत्वसम्बन्धेन धावन विशिष्टं दर्शनं। तदा धावनस्य कारकान्वयित्वं नास्ति, अपितु तत्तत् शक्त्या धावनस्य दृशी क्रियायाम् अन्वयः इति कृत्वा वस्तुतः अत्र लक्षणं संघटते इत्यस्य अभिप्रायः वर्तते। को अभिप्रायः लिंगसंख्या कारका अनन्वयित्वम् इति लक्षणस्य अङ्गीकारेपि अत्र असत्वरूपतायाः भङ्गः न भवति इति पक्षान्तरम् अत्र प्रतिपादितं वर्तते मूले। किन्तु अनयोः द्वयोः पक्षयोः सम्यक् निरूपणं प्रतिपादनं शब्दरत्ने पुनरेकवारम् आगच्छति। अत्रैव ग्रन्थे मूलग्रन्थे प्रसङ्गः समाप्तः। अहमिदानीं पुनरेकवारं यतः इदं प्रकरणम् आरब्धं ततः आरभ्य शब्दरत्नम् अग्रे पाठयामि। भवतां कृते पृष्ठसङ्ख्याम् अहं वदामि एकवारं। पृष्ठसङ्ख्या वर्तते अत्र भावप्रधानम् आख्यातं सत्त्वप्रधानानि। इदानीं पृष्ठसङ्ख्या 656 657 इत्यत्र भवन्तः पश्यन्तु। मूले आगतमासीत् भावप्रधानम् आख्यातम् इति यास्कवचनं। तस्य व्याख्यानम् इदानीं शब्दरत्नकारः हरिदीक्षितः करोति। ज्ञायते एव भवद्भिः अस्माभिरपि प्रतिपादितम् आख्यातपदेन नव्यानां वैयाकरणानां मते तिङन्तमेव ग्राह्यं, न वा धातुः न वा तत्र ति प्रत्ययः तिङ् प्रत्ययः। यथा आख्यातमित्यत्र आख्यातपदेन तिङन्तं गृह्यते तथैव सत्त्वप्रधानानि नामानि इत्यत्र प्रकृतिभूतानि प्रातिपदिकानि नैव ग्राह्याणि, अपितु नामानि इत्यनेनापि तत्र सुबन्तानां ग्रहणं भवतीति हरिदीक्षितस्य शब्दरत्नकारस्य मतं वर्तते। तथैव व्याख्यानं करोति। किञ्च तत्र निरुक्तस्य भाष्यं तत्रत्यम् अस्माभिः यदा दृश्यते पर्यालोच्यते तस्माद् भाष्यादपि इदमेव आयाति यत् निरुक्तकारस्य यास्कस्यापि तत्र आख्यातपदेन तिङन्तमेव अभिप्रेतं, नामपदेन सुबन्तमेव अभिप्रेतम्। इदानीं तदेव आरब्धं। वदति भावप्रधानं किमस्ति? पचति पठति इत्यादिषु स्थलेषु
के पचति इत्यनेन के अर्थाः उक्ताः भवन्ति तदा तत्र वदति तत्र भाष्यकारः भाव काल कारक संख्याः चत्वारः अर्थाः आख्यातस्य आख्यातस्य धावति पचति इत्यादीनां तिगन्तानां चत्वारः अर्थाः सन्ति के अर्थाः तत्र भावः क्रिया कालः वर्तमानादिकालः कारकं कर्तृकारकं कर्मकारकं वा आख्यातस्थले कारकद्वयमेव भवति अन्यत् कारकं न भवति तत्र सुबन्तपदेन अन्येषां कारकाणां प्रतीतिर्जायतां किन्तु तिगन्तेन पदेन केवलं कारकद्वयमेव प्रतीयते कर्तृकारकम् अथ च कर्मकारकं कृतप्रत्ययेन तु सर्वाणि अपि कारकाणि प्रतीयन्ते यतः तिङ् प्रत्ययानां कर्तरि कर्मणि करणे इत्यादिषु सर्वेषु अर्थेषु अभिधानं वर्तते किन्तु तिङ् प्रत्ययानां तु त्रिषु अर्थेषु अभिधानं कर्तरि कर्मणि भावे च अतएव आख्यातस्थले आख्यातेन तिङ् प्रत्ययेन तावत् कारकद्वयस्य प्रतीतिः कर्तृप्रत्ययस्थले कर्तृकारकस्य प्रतीतिः कर्मकारकस्थले कर्मप्रत्ययस्थले कर्मकारकस्य प्रतीतिः एवं स्थितिः वर्तते अतः पचतीति आख्यातेन भाव काल कारक संख्याः चत्वारः अर्थाः आख्यातस्य सन्ति तेषु चतुर्षु अर्थेषु कस्य प्राधान्यं तदा उच्यते भावः प्रधानं धात्वर्थः यः भावः तस्य प्राधान्यं भवति इति तदभाष्यकारः नाम निरुक्तभाष्यकारः निरुक्तभाष्यकृता भावप्रधानम् आख्यातम् अस्य विवरणं यदा कृतं तदा तेन प्रत्यपादि यत् आख्यातस्य चत्वारः अर्थाः भवन्ति के अर्थाः तत्र भावः कालः संख्या अथ च कारकं तेषु अर्थेषु इदानीं भावस्य भावनायाः भावनानां नैव मीमांसक सम्मता भावना इदानीं भावना तावत् व्यापारस्य प्राधान्यं भवति इति तत्र प्रतिपादितं यद्यपि अस्य वचनस्य मीमांसक दिशापि संगतिर्भवति यतोहि मीमांसकानां मते ति प्रत्ययेन भावः भावनापि उच्यते कालः अपि उच्यते कर्तृत्वं कर्मत्वं कारकमपि उच्यते तत्र भावस्य प्राधान्यं तैरपि अङ्गीक्रियते किन्तु तन्मते यदि तद्दिशा भावस्य प्रत्यार्थस्य प्राधान्यं वक्तव्यं चेत् भावप्रधानम् आख्यातम् इति वचनस्य आवश्यकता एव नास्ति विशेषनियमस्य प्रयोजनमेव नास्ति इदं वचनं तु प्रकृतिप्रत्ययौ साहार्थं ब्रूतः तत्र प्रत्यार्थस्य प्राधान्यम् इति नियमेन औत्सर्गिकं यत् प्रत्यार्थ प्राधान्यम् अवाप्तं तस्य बाधनाय यास्केन इदं वचनम् अस्य वचनस्य तदेव आवश्यकता भवति यदा अत्र भावपदेन प्रकृत्यर्थः धात्वर्थः भावः व्यापारः क्रियते व्यापारस्य प्राधान्यं तावत् तत्र सामान्यनियमेन नैव प्राप्तम् एतावता अत्र अपवादभूतः नियमः वर्तते भावप्रधानम् आख्यातम् तर्हि एवमेव पुनः पाचकः इत्यत्रापि भावस्य प्राधान्यं प्राप्तं तदा उक्तं नैव एवं न भवति तत्र पुनः सत्त्वप्रधानानि नामानि नाम प्रातिपदिकं यदस्ति तत्र धात्वर्थस्य प्राधान्यं नास्ति अपि तु तत्र प्रत्यार्थस्य प्राधान्यम् अतः अत्र भावपदेन नैव भावना प्रत्यर्थभावना अपि तु भावपदेन अत्र धात्वर्थः व्यापारः यदा गृह्यते तदा एव अस्य वचनस्य तत्र सफलता सिद्ध्यति नो चेत् यदि प्रत्यार्थरूपायाः भावनायाः प्राधान्यम् अनेन वचनेन यदि उच्यते तदा तु सामान्यनियमेनैव प्रत्यार्थभूतायाः भावनायाः प्राधान्यं प्राप्तमेव तर्हि भावप्रधानमाख्यातम् इति वचनस्य आवश्यकता न भवति इदं सर्वं बहु सम्यक् रूपेण रामकृष्णाचार्यालुवर्यैः स्वीयायां टीकायां सम्यक् प्रतिपादितं सा टीका अवलोक्यते चेत् एतद्वचने मन्येऽहं संस्थितिर्नावशिष्टा अतः स ग्रन्थः सा टीका भवद्भिरपि अवश्यम् अवलोकनीया इदानीं भावकालकारक संख्याः चत्वारो अर्थाख्यातस्य तत्र भावः प्रधानम् इति तदर्थं तदभाष्यकारः निरुक्तभाष्यकारः आह एवं तत्र वर्तते नामानि इति नामानि यथा मया उक्तं प्राचीनानां मते आख्यातपदेन यदा अत्र धातु गृह्यते तदा नामपदेन प्रकृतिभूतं प्रातिपदिकं ग्राह्यं किन्तु एतेषां मते आख्यातपदेन तिगन्तं गृहीतम् अतः एतन्मते नामपदेन तुल्यन्यायेन सुबन्तं ग्राह्यम् अतः वाक्ये द्वयं भवति आख्यातम् अर्थात् तिगन्तं
नाम अर्थात सुबन्तम्, अतः नामपदेन सुबन्तं ग्राह्यम्। इदानीम् अयमत्र अभिप्रायः वर्तते, स्वातन्त्र्येण यदा नामाख्याताभ्याम् अर्थोपस्थितिः वर्तते तत्र तु किं भवति, एकत्र भावस्य प्राधान्यं, धात्वर्थस्य प्राधान्यम्, अपरत्र सत्त्वस्य द्रव्यस्य प्राधान्यं भवति। किन्तु एकस्मिन् वाक्ये यदा आख्यातमपि अस्ति नाम अपि अस्ति तदा तु तत्र आख्यातार्थस्य भावस्य धात्वर्थस्यैव प्राधान्यं भवति इति अग्रे स्वयमेव इदानीं हरिदीक्षितेन तद्भाष्यकारेण च प्रतिपाद्यते। तदेव वदति अग्रे, नामानीति नामपदेन सुबन्तञ्चैति तद्भाष्ये स्पष्टम्। अर्थात् निरुक्तभाष्ये इदमपि सुस्पष्टतया प्रतिपादितं यत् भावप्रधानमाख्यातम् इत्यत्र आख्यातपदेन यथा तिङन्तं गृह्यते तथैव नामपदेन सुबन्तं गृह्यते इति तत्रैव भाष्ये सुस्पष्टं वर्तते। इदानीं पुनः एका शङ्का भवति, सत्त्वप्रधानानि नामानि इति वाक्येन सर्वेषां सुबन्तानां सत्त्वप्रधानत्वं प्रतिपादितं, तत्र निरुक्ताचार्येण यास्केन इदं विपरीतं भवति। कुतः? अव्ययप्रकृतिकानि यानि सुबन्तानि सन्ति तत्र सत्त्वमेव न प्रतीयते, द्रव्यस्य प्रतीतिरेव नास्ति, अतः सर्वाणि नामानि सत्त्वप्रधानानि इति वक्तुं कथं शक्यते? अतः इदानीं वक्ति अत्र नामपदेन सर्वं सकलं सुबन्तं नैव ग्राह्यम्, अपि तु अव्ययातिरिक्तानि नामानि सुबन्तानि अत्र नामपदेन ग्राह्याणि सन्ति। अतः अव्ययानां सुबन्तत्वेपि असत्त्वप्रधानत्वेपि इदानीं दोषः नास्ति। अन्यथा सुबन्तत्वावच्छेदेन सर्वेषां सुबन्तानां यदि सत्त्वप्रधानत्वम् इति लक्षणम् उच्यते तदा इदं लक्षणं तत्र अव्ययेषु न घटते इति कृत्वा ग्रन्थकारः वदति अत्र नामपदेन कीदृशं नाम ग्राह्यम्, अत्र नामपदेन अव्ययातिरिक्तं नाम ग्राह्यम्, यतो हि अव्ययेन सत्त्वस्य प्रतीतिर्नास्ति। अर्थात् यः अव्ययार्थः वर्तते तस्मिन् अव्ययार्थे लिङ्गमपि न भवति, संख्यापि न भवति, अतः लिङ्गसंख्या अनन्वयित्वेन तस्य असत्त्वभूतत्वात्, अतः अत्र सत्त्वप्रधानं यल्लक्षणं सुबन्तस्य प्रतिपादितं तस्मिन् लक्षणे नामपदेन अव्ययातिरिक्तं नामग्राह्यम् इति शब्दरत्नकारः हरिदीक्षितः वक्ति। तदेव नामपदेन सुबन्तमिति च तद्भाष्ये स्पष्टं, तच्च अव्ययातिरिक्तम् इति अन्यत्र निरूपितम्। इदानीं नामपदेन सुबन्तं ग्राह्यम् इति व्युत्पत्त्यापि प्रमाणयति। नामपदस्य व्युत्पत्तिरपि वर्तते। का व्युत्पत्तिः? नमन्ति आख्यातार्थं प्रति विशेषणी भवन्ति यानि तानि नामानि। पश्यतु, अत्र नमन्ति विशेषणी भवन्ति कम अर्थं प्रति? तदा आख्यातार्थं प्रति। अतः अत्र पश्यतु, यद्यपि अनेन व्याख्यानेन सुस्पष्टतया इदं न ज्ञायते अनया व्युत्पत्त्या सुबन्तमेव नामपदेन ग्राह्यं, किन्तु भैरवीकारेण अवतरणे प्रोक्तं व्युत्पत्त्यापि नामपदस्य सुबन्तपरत्वं वक्ति हरिदीक्षितः। कथं? पश्यतु, वाक्ये तत्र आख्यातं विशेष्यं भवति, वस्तुतः आख्यातं विशेष्यं न भवति, शब्दयोः परस्परं विशेषविशेषणभावः नास्ति इति बहुधा अस्माभिः प्रतिपादितं। तथापि उच्यते आख्यातं विशेष्यं सुबन्तं विशेषणम्, एवम् अस्माभिः उच्यते। यथा हरिणापि प्रोक्तं सुबन्तं हि यथा अनेकं तिङन्तस्य विशेषणं। सुबन्तं विशेषणं कथं भवति, तिङन्तं विशेष्यं कथं भवति? तदा स्वयमेव व्याख्यातं हरिदीक्षितेन सुबन्तपदेन तदर्थः ग्राह्यः, तिङन्तपदेन च तदर्थः ग्राह्यः। एवञ्च किं भवति वाक्ये तत्र आख्यातार्थं प्रति सुबन्तार्थः विशेषणं भवति, तेन तदवाच्यके सुबन्ते तदवाच्यके तिङन्ते वा विशेष्यत्वं विशेषणत्वं गम्यते। एवञ्च केवलस्य प्रकृतिभूतस्य प्रात्पदिकस्य विशेषणत्वं वाक्ये नाङ्गीक्रियते, अपि तु सप्रकृतिकस्य सुबन्तस्यैव तत्र विशेषणत्वं, तत्र प्रत्ययसहितस्यैव
आख्यातस्य तिगन्तस्य विशेष्यत्वम्। अतः नमन्ति आख्यातार्थं प्रति विशेषणी भवन्ति इत्युक्तयापि नामपदेन सुबन्तम् इत्येव अर्थः आयाति। यतो हि सुबन्तस्यैव विशेषणता, न तु केवलं प्रकृतिभूतस्य प्रात्पदिकस्य आख्यातं प्रति विशेषणता भवति। अतः अनया व्युत्पत्त्या अपि साधयति यत् अत्र नामपदेन निरुक्तवचने सुबन्तं ग्राह्यं। तदेव वदति नमन्ति आख्यातार्थं प्रति विशेषणी भवन्ति इति नामानि तद व्युत्पत्तिः निरुक्तभाष्ये दर्शिता। इयं व्युत्पत्तिः स्वयमेव निरुक्तभाष्यकारेण तदभाष्ये दर्शिता वर्तते। इदानीं अत्र भवता सर्वैः इदम् अवश्यं ध्येयम्। एकः विचारः अत्र आगच्छति। वैयाकरणाः वदन्ति भावप्रधानम् आख्यातम्। नैयायिकः वदति भवेन्न आख्यातस्य भावप्रधानत्वं धात्वर्थप्रधानत्वम् अङ्गीक्रियताम्। अथापि प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः एव अङ्गीक्रियताम्। प्रथमान्तार्थमुख्यविशेष्यक शाब्दबोधः अङ्गीकारे भावप्रधानम् आख्यातम् इति वचनविरोधः मम मते नास्ति। कथं नास्ति? तत्र वदति यत्र पूर्वं नैयायिकस्य पूर्वपक्षः अभिप्रायः कः वर्तते। तत्र नैयायिकस्य कः अभिप्रायः, शङ्कायाः मूलं किं, तत्र वैयाकरणस्य उत्तरं किं। वैयाकरणः वदति निरुक्तभाष्य पर्यालोचनेन अस्य निरुक्तवचनस्य अन्यथा व्याख्यानम् अन्यद् व्याख्यानं त्वया कर्तुं न शक्यते। सः वदति किम् अन्यथा व्याख्यानं तस्य नैयायिकस्य? सः वदति यथा घटः इति उच्यमाने घटपदेन प्रात्पदिकेन पंच अर्थाः गम्यन्ते प्रतीयन्ते। पंचसु अर्थेषु उपस्थितेषु तत्र द्रव्यस्य प्राधान्यं भवति। एवं स्थितिः वर्तते। अतएव पुंस्त्व एकत्व विशिष्टः घटः इत्यनेन बोधः जायते। अर्थात् पंचकं प्रात्पदिकार्थः इति पक्षे तत्र विभक्त्या द्योत्यं तत्र एकत्वं कर्मत्वादिकं भवति। अतः सर्वेषां विशेषणता द्रव्यस्य विशेष्यता प्रधानता भवति। एवं तत्र स्थितिः वर्तते पंचकं प्रात्पदिकार्थ इति पक्षे। तदवदेव पंचकं धात्वर्थः इत्यपि पक्षः वर्तते। तत्रापि किं भवति? क्रिया क्रियात्वं संख्या कालः कारकम् इमे पंच अर्थाः धात्वर्थस्य सन्ति। अतः यथा पंचकं प्रात्पदिकार्थ इति पक्षः तथैव पंचकं धात्वर्थः इत्यपि पक्षः वर्तते। तत्र साधनादीनां द्योतकस्तावत् तिङ् प्रत्ययः इति अस्मिन् मते भवति। यदा पंचकं धात्वर्थः तदा कारकमपि धातुवाच्यं, संख्यापि धातुवाच्या, क्रियापि धातुवाच्या, कालोपि धातुवाच्यः, क्रियात्वमपि धातुवाच्यम्। एवं स्थितिः वर्तते। तत्र वर्तमानकालादीनां द्योतकत्वं प्रत्यये अङ्गीक्रियते। अस्यां स्थितौ यत्र केवलम् आख्यातं वर्तते पचतीति तत्र धात्वर्थस्य भावस्य प्राधान्यम् अङ्गीक्रियताम्। यत्र केवलं घटः पटः इत्यादीनां सुबन्तानाम् अर्थविचारः तत्र द्रव्यस्य प्राधान्यम् अङ्गीक्रियताम्। किन्तु यदा चैत्रः पचति घटः भवति इति सुबन्त तिगन्त घटितं वाक्यं वर्तते तदा तु प्रथमान्तार्थ मुख्य विशेष्यकः एव शाब्दबोधः अङ्गीक्रियताम्। भावप्रधानम् आख्यातम् इति वचनेन इदानीं विरोधः नास्ति। कुतः? स्वातन्त्र्येण यदा आख्यातेन अर्थोपस्थितिः तत्र भावस्य धात्वर्थस्य प्राधान्यं, यत्र स्वातन्त्र्येण सुबन्तेन पंचानाम् अर्थानाम् उपस्थितिः तत्र द्रव्यस्य प्राधान्यम् अङ्गीक्रियताम्। किन्तु यत्र वाक्ये सुबन्तं तिगन्तं तत्र द्वे वर्तेते तादृशे वाक्ये तत्र धात्वर्थ मुख्य विशेष्यकः शाब्दबोधः नैव अङ्गीक्रियताम्, अपितु तत्र प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः अङ्गीक्रियताम्। एवञ्च ईदृशे व्याख्याने भावप्रधानम् आख्यातम् इति वचनेन साकम् अस्माकं नैयायिकानां कश्चन विरोधः नास्ति इति नैयायिकः वदति। तदा हरिदीक्षितः इदानीं वक्ति अस्य भाष्यस्य ईदृशं व्याख्यानम् अन्यद् व्याख्यानम् अन्य प्रकारेण व्याख्यानं
त्वया कर्तुं न शक्यते यतो हि सुस्पष्टतया निरुक्ते उक्तं वर्तते अथ च तद् भाष्येपि तथा व्याख्यानं वर्तते येन व्याख्यानेन येन अग्रिमेण निरुक्तवचनेन तत्र सत्वापेक्षया प्रात्पदिकार्थापेक्षया धात्वर्थस्य भावस्य प्राधान्यं गम्यते कथं तत्सर्वं निरुक्तवचनं तत्रत्यं भाष्यञ्च इदानीं वदति शब्दरत्नकारः हरिदीक्षितः किमस्ति तत्र पश्यतु किञ्च एतन्निरुक्तोत्तरं किञ्च अर्थात् एतावत्पर्यन्तम् उक्तं क्रिया मुख्य विशेषकः शाब्दबोधः किन्तु कश्चन अस्य निरुक्तस्य अन्यथा व्याख्यानं करोति तं प्रति वदति किञ्च एतन्निरुक्तोत्तरम् एतन्नाम भावप्रधानमाख्यातं सत्वप्रधानानि नामानि इत्येवं रूपं यन्निरुक्तवचनम् इति वचनम् उक्त्वा पुनः यास्कः वदति अग्रे वदति किं वदति पश्यतु किञ्च एतन्निरुक्तोत्तरं यत्र उभे भावप्रधाने भवता इति निरुक्ते उक्तम् स्वस्पष्टतया तत्र उक्तं यत्र उभे भवतः यत्र वाक्ये नामाख्याते भवतः तदा ते भावप्रधाने भवतः अर्थात यदा स्वातंत्रेण अर्थोपस्थितिः तदा तु नामस्थले सत्वस्य प्राधान्यम् आख्याते भावस्य प्राधान्यं किन्तु यदा एकस्मिन् वाक्ये उभयोः प्रयोगः यथा चैत्रः पचति इत्यादिषु स्थलेषु यत्र नामाख्याते उभे वर्तेते तदा ते नामाख्याते भावप्रधाने अर्थात तद्वाक्यं भावप्रधानं भवति तत्र भावमुख्यविशेषकः एव शाब्दबोधः भवति एतावता अस्य वचनस्य व्याख्यानान्तरम् अन्यप्रकारेण व्याख्यानं नैयायिकेन अन्येन वा कर्तुं न शक्यते अतः अस्मात् निरुक्तवचनात् सुस्पष्टतया भाति यत् वाक्ये भावमुख्यविशेषकः एव शाब्दबोधः क्रिया मुख्यविशेषकः एव शाब्दबोधः तत्र द्रव्यमुख्यविशेषकः अर्थात् प्रथमान्तार्थमुख्यविशेषकः शाब्दबोधः नैव भवति इति अस्मात् निरुक्तवचनात् सुस्पष्टतया ज्ञायते अग्रिमं यन्निरुक्तवचनं तेन इदमेव आयाति पुनश्च तत्रत्यं भाष्यमपि पश्यन्तु किं तद्भाष्यं किञ्च एतन्निरुक्तोत्तरं यत्र उभे अर्थात नामाख्याते भवतः तत्र भावप्रधाने भवतः इति निरुक्ते उक्तं व्याख्यानमिदानीं भाष्यं तत् यत्र उभे यस्मिन् वाक्ये उभे उभे नामाख्याते भवतः तत्र वाक्ये तत्र ते अर्थात नामाख्याते भावप्रधाने क्रियाप्रधाने इत्यर्थकतया च तद्भाष्ये तद्व्याख्यातं निरुक्तोत्तरं यद्वचनं वर्तते तस्य वचनस्य क्रियाप्रधानपरकत्वमेव व्याख्यानं तद्भाष्यात् प्रतीयते अग्रिमेण निरुक्तवचनेनापि यत्र उभयोः प्रयोगः तत्र भावस्यैव प्राधान्यं प्रतिपाद्यते अतः एतन्निरुक्तोत्तरं यन्निरुक्तं तस्य निरुक्तस्य व्याख्यानभूतं यद्भाष्यं ताभ्याम् इदमेव आयाति यत् वाक्ये भावस्य मुख्य विशेष्यता भवति न तु प्रथमान्तार्थस्य मुख्य विशेष्यता अतः एतस्य निरुक्तवचनस्य एतस्य नाम भावप्रधानमाख्यातं सत्वप्रधानानि नामानि इत्यस्य निरुक्तवचनस्य अन्यद् व्याख्यानं यद् नैयायिकैः क्रियते तद् व्याख्यानम् अस्माभिः नैव आदरणीयं कुतः उत्तरनिरुक्त विरोधात् अथ च तद्भाष्य विरोधाच्च तदेव अत्र वक्ति किञ्च एतन्निरुक्तोत्तरं यत्रोभे भावप्रधाने भवतः इति निरुक्ते उक्तम् यत्रोभे नामाख्याते भवतः वाक्ये तत्र वाक्ये ते भावप्रधाने क्रियाप्रधाने इत्यर्थकतया च तद्भाष्ये तद्व्याख्यातं नाम उत्तरं यन्निरुक्तं तन्निरुक्तं व्याख्यातं भाष्ये अतः पूर्वनिरुक्तस्य नाम भावप्रधानमाख्यातं सत्वप्रधानानि नामानि इति निरुक्तस्य व्याख्यानान्तरं नादरणीयम् अन्यद् व्याख्यानं यथा पूर्वं मया उक्तं पंचकं प्रात्पदिकार्थः इतिवत् पंचकं धात्वर्थः इति अङ्गीकृत्य केवलम् आख्यातस्थले धात्वर्थस्य प्राधान्यं किन्तु यत्र सुबन्तं तिङन्तं द्वयं प्रयुज्यते तत्र प्रथमान्तार्थस्य मुख्यत्वम् इति यन्नैयायिकम् अस्य वचनस्य व्याख्यानं प्रतिपादितं तद् अग्राह्यम् अनादरणीयम् किञ्च
इदानीं दोषोऽपि अस्ति, भाष्यविरोधोऽपि अस्ति। किमस्ति तत्र प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः अङ्गीक्रियताम् अथवा पचति भवति पठति इत्यादिषु प्रत्यार्थविशेष्यकः बोधः अङ्गीक्रियताम् उभयथापि भाष्यविरोधः समायाति। भाष्यकृता एकं वाक्यं प्रदत्तं। किं वाक्यमस्ति तत्र? वाक्यं वर्तते अपचद ओदनं देवदत्तं पश्य इति आपत्तिः दत्ता। कदा? प्रत्यार्थ मुख्य विशेष्यकः शाब्दबोधः यदा अङ्गीक्रियते तदा। किमस्ति पश्यतु, वाक्यं भवति अपचत ओदनं देवदत्तः पश्य। शुद्धं वाक्यं भवति, अर्थात देवदत्तः ओदनम् अपचत इति त्वं पश्य, एवं योजना वर्तते। शाब्दबोधः वस्तुतः वैयाकरणानां नये शाब्दबोधः भवति। तत्र ओदनकर्मकं देवदत्तकर्तृकं यत् पचनं तत्कर्मकं प्रेरणाविषयीभूतं त्वत्कर्तृकं दर्शनम् इति क्रिया मुख्य विशेष्यकः शाब्दबोधः भवति। शाब्दबोधप्रक्रिया पूर्वं मया प्रोक्ता, अतः अत्र कालं नैव अधिकं यापयामि। अतः अत्र किं भवति? देवदत्तकर्तृकम् ओदनकर्मकं यत् पचनं तत् पचनम् इदानीं कर्मत्वेन दृशिक्रियायाम् अन्वितं। कर्मोपस्थापकं पदम् अपचद इति वर्तते, तत्र द्वितीया न भवति। कुतः द्वितीया न भवति? तत्र द्वितीयायाः योग्यता नास्ति, सुविभक्तेः योग्यता नास्ति अप्रातिपदिकत्वात्। किन्तु यदा प्रत्ययार्थस्य प्राधान्यम् अङ्गीक्रियते तदा तु अत्र द्वितीयायाः आपत्तिः स्यात्, देवदत्तम् इति स्यात् इति भगवता भाष्यकृता प्रोक्तमस्ति। कथं? यदा प्रत्ययार्थस्य प्राधान्यं तदा तत्र ओदनम् अपचत देवदत्तः इत्यस्य शाब्दबोधः भवति ओदनकर्मक विक्लित्यनुकूल देवदत्तः। तथैव पश्य इत्यस्य प्रेरणा विषयीभूत दर्शनाश्रयस्त्वं। यदा प्रत्यार्थः कर्ता प्रधानं भवति तदा ओदनकर्मक भूतकालिक विक्लित्यनुकूल व्यापाराश्रयः इति बोधः। आश्रयस्य च प्रत्यार्थस्य अभेद संबंधेन प्रथमान्तार्थे देवदत्ते अन्वयः कार्यः। इदानीं वाक्ये सर्वप्रधानीभूतः अर्थः देवदत्त पदार्थः प्रथमान्तार्थः, तस्यैव प्रथमान्तार्थस्य दृशिक्रियायाम् अन्वयः वाच्यः। दृशिक्रियायां यदा प्रधानीभूतस्य देवदत्तस्य प्रथमान्तार्थस्य अन्वयः तदा कर्मत्वोपस्थापकम् इदानीं देवदत्तेति प्रातिपदिकं। तस्मात् प्रातिपदिकात् तत्र द्वितीया स्यात् कर्मणः अनुक्तत्वात्। यद्यपि अपचत इत्यनेन कर्ता उक्तः, प्रातिपदिकार्थे तत्र प्रथमा प्राप्ता, किन्तु पश्य इति प्रधानीभूता क्रिया तां क्रियां प्रति यत्कर्मत्वं कर्मत्वानुरोधिनी या द्वितीया सा द्वितीया बलवती, प्रधानकार्यं सर्वतो बलवदिति नियमात्। अतः अंतरंगां प्रथमां प्रबाध्य तत्र द्वितीयायाः आपत्तिः प्रदर्शिता भगवता भाष्यकारेण प्रथमान्तार्थ मुख्य विशेष्यक शाब्दबोधे। अतः अनेन व्युत्पादनेन दोषदानेन तत्र पक्षद्वयमपि खण्डितं भवति। प्रत्यार्थ विशेष्यकः शाब्दबोधः अयमपि पक्षः, अथ च प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः अयमपि पक्षः भाष्यविरुद्धः अनेन ज्ञायते। अतः तिगन्तस्थले प्रत्यार्थ प्राधान्यम् अथवा वाक्ये प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः इदं द्वयमपि नादर्तव्यम् अस्माभिः वैयाकरण तदेव वदति। किंच कर्तृविशेष्यक बोधे अपचदोदनं देवदत्तं पश्येति प्रयोगः सत्रिविधायक भाष्य कैयटयोः अपादितः। यद्यपि अंतरंगा प्रथमा तथापि प्रधानानुरोधिनी द्वितीया बलवती इति तदाशयः भाष्यास्यः इत्यर्थः। अतः आख्यातस्थले तत्र प्रत्यार्थस्य प्राधान्यम् अथवा शाब्दबोधे अस्माभिः प्रथमान्तार्थस्य मुख्य विशेष्यता इदं पक्षद्वयमपि भाष्य विरुद्धत्वात् उपेक्ष्यम्। अतः निरुक्तवचनस्य अन्यद् व्याख्यानं कृत्वा नैयायिकाः प्रथमान्तार्थ मुख्य विशेष्यकं शाब्दबोधं प्रतिपादयन्ति तन्नयुक्तम् इति वैयाकरणः हरिदीक्षितः इदानीं ब्रवीति। तदेव तदनुसारेण पश्यति। यथा प्रथमान्तार्थ मुख्य विशेष्यक शाब्दबोधाङ्गीकारे अथवा आख्यातस्थले प्रत्यार्थस्य कर्तुः विशेष्यत्वाङ्गीकारे अपचत ओदनं देवदत्तं पश्य
इति प्रयोगस्य आपत्तिः भगवता दत्ता वर्तते तदवदेव पश्य मृगो धावत् इत्यत्रापि द्वितीयायाः आपादनं वर्तते। तदनुसारेणैव अत्रापि मूले द्वितीयायाः आपादनं कृतं वर्तते। पश्य मृगो धावत् इत्यत्रापि यदि प्रत्ययार्थस्य प्राधान्यम् उच्यते अथवा प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः अङ्गीक्रियते तदा यथा अपचदोदनं देवदत्तं पश्य इत्यत्र देवदत्तम् इत्यत्र द्वितीयायाः आपादनम् आपत्तिः तदवदेव पश्य मृगो धावत् इति वाक्ये यदि मृगपदार्थस्य प्रथमान्तार्थस्य मुख्यां विशेष्यताम् अङ्गीकृत्य तस्य मृगस्य कर्मत्वेन दृशिक्रियायाम् अन्वयः क्रियते तदा मृगपदात् द्वितीयायाः आपत्तिः स्यादेव। अतः आख्यातस्थले प्रत्यार्थस्य प्राधान्यं वाक्ये वा वाक्यजन्यबोधे वा प्रथमान्तार्थ मुख्य विशेष्यकः नैव वाच्यः। इदानीं वैयाकरणानाम् इदं मतम् अत्र वर्तते। इतः अग्रे पुनः वयं पाठं श्वः सारयामः। अस्तु, धन्यवादः सर्वेषाम्।